संस्कृत पाली प्राकृत प्राच्य भाषा विभाग अथ च लक्ष्मणपुरस्थ उत्तर प्रदेश संस्कृत संस्थानम इत्यनयोः संस्थानयोः संयुक्त तत्त्वावधाने संस्कृत सप्ताह समारोहस्य अस्मिन् अवसरे भारतीय ज्ञान परंपरायां संस्कृतस्य योगदानम् इति विषयम् अधिकृत्य समायोज्यमानायां व्याख्यान संगोष्ठ्याम् अस्याम् अभिमंचं विराजमानाः संस्कृत पाली प्राकृत प्राच्य भाषा विभागस्य विभागाध्यक्षराः मदीयाः गुरवः एतेषां चरणकमलेषु संदृश्य शास्त्राध्ययनस्य सौभाग्यं मया सम्प्राप्तं वस्तुतस्तु धन्योऽहम्। एते वर्तन्ते राष्ट्रपति सम्मानेन सम्मानिताः विश्वविश्रुताः आचार्याः प्रोफेसर हरिदत्त शर्मा महाभागाः। अथ च केन्द्रीय संस्कृत विश्वविद्यालयस्य गंगानाथ झा परिसरस्य निदेशकाः मदीयाः गुरुकल्पाः विविध विद्या विशारदाः प्रोफेसर ललित कुमार त्रिपाठीवर्याः अभिमंचं विराजमानाः काशी हिंदू विश्वविद्यालयतः समायाताः आचार्याः श्रीमन्तः प्रोफेसर सरदिन्दु कुमार त्रिपाठीवर्याः अभिमंचं विराजमानः लक्ष्मणपुरतः समायातः सह आचार्यः मित्रमयः डॉक्टर सत्यदेववर्याः अभिमंचं विराजमानाः एव संस्कृत पाली प्राकृत प्राच्य भाषा विभागस्य सहाचार्याः डॉक्टर निरुपमा त्रिपाठीवर्याः अभिमंचं विराजमानाः संस्कृत विभागीयाः सर्वे सर्वाश्च सम्मानिताः सहायकाचार्याः प्रेरणासः विद्यार्थिनः शोधार्थिनश्च भवद्भ्यः भवतीभ्यश्च मदीयांसि भूयांसि नमांसि। मान्याः अस्याः व्याख्यान संगोष्ठ्याः विषयोऽयं भारतीय ज्ञान परंपरायां संस्कृतस्य योगदानम्। यदि विषयस्य व्यवस्थित रूपेण निरूपणं भवति तर्हि तस्य कृते प्रतिज्ञा आवश्यकी भवति। आङ्ग्लभाषायाम् उच्यते हाइपोथेटिकल एजम्पशन। तर्हि मया चिन्तितम् एव अस्य विषयस्य का भवितुं शक्यते प्रतिज्ञा। What could be the hypothetical assumption of this subject? तर्हि मया चिन्तितं सप्तावयो वाक्यम् एव अस्य विषयस्य प्रतिज्ञारूपेण अभिज्ञायते। तर्हि किं वर्तते सप्तावयो वाक्यं? प्रथमं वाक्यमस्ति भवतीनां च समक्षं समुपस्थापयामि भारतीय ज्ञान परंपरायाः किमस्ति वैशिष्ट्यम् इत्यस्य ज्ञानम् अपेक्षितमस्ति। यदि भारतीय ज्ञान परंपरायाः वैशिष्ट्यस्य ज्ञानं सम्यक्तया भवितुं शक्यते तर्हि भारतीय ज्ञान परंपरायाः किं स्वरूपमस्ति इत्यस्य ज्ञानं न भवितुं शक्यते। अतएव भारतीय ज्ञान परंपरायाः
linguistic. And after that, the concept of dark age is coming. And dark age has outdated the Latin intellectual tradition and Greek intellectual tradition. Then the Renaissance has come. The Renaissance has outdated the Greek intellectual tradition, Latin intellectual tradition, and dark age, and then it has survived. Then Renaissance also has been demolished by the industrialization, or we can say the modernism, and then modernism has been also demolished by the postmodernism. So एक आधार परंपरा अब पूर्वोत्तर आधार परंपरा अस्ति तत्काल आधार परंपरा तिरस्कृत्य एव पल्लविता समुत्पन्ना अभूत्। पाश्चात्य ज्ञान परंपरायां ज्ञानस्य स्वरूपं किमस्ति? ज्ञानम् इत्युक्ते शक्ति, knowledge is power, but अस्माकं ज्ञान परंपरायां ज्ञानं गुणः वर्तते, knowledge is virtue। तर्हि भारतीय ज्ञान परंपरा पाश्चात्य ज्ञान परंपरा अनयोः ज्ञान परंपरयोः किमस्ति भेदः इत्यस्य परिचर्चा संक्षिप्तरूपेण भवतां सर्वेषां समक्षम् अभूत्। तृतीयमस्ति भारतीय ज्ञान परंपरायाः ज्ञानार्थं संस्कृतम् एव मुख्यं प्रवेशद्वारम्। Without the knowledge of the Sanskrit, you can't enter into India's intellectual, spiritual, and philosophical heritage. Why? What is the attribute of the Sanskrit? Sanskrit is the most enhanced language. It is most sophisticated language. It is borderline scientific language. It is trans-regional language. It is trans-cultural language. It is ancient Indian academic language. Sanskrit is the operator of the greater Indian intellectual tradition. Without the knowledge of Sanskrit, we can't know the India. We can't know the Indian intellectual tradition. So Sanskrit किं वैशिष्ट्यम् अस्ति? इयं भाषा प्रसिद्धा भाषा, परिमाणिता भाषा, इयं भाषा वैज्ञानिकी भाषा, बृहत्तर भारतं प्रति इयं भाषा तु अवच्छिन्ना, अर्थात् it has pervaded all the intellectual traditions of the India. Now चतुर्थं प्रतिज्ञावाक्यं किमस्ति? भारतीय ज्ञान प्रणाल्या एव भारतीय ज्ञान परम्परायाः तात्विकं ज्ञानं भवितुं शक्यते। भारतीय ज्ञान प्रणाली इत्युक्ते Indian knowledge system. Through the Indian knowledge system, we can know the Indian intellectual tradition. So Indian knowledge system is a tool of knowing the Indian intellectual tradition. भारतीय ज्ञान प्रणाली किमस्ति? निमित्तमस्ति कस्यचित् भारतीय ज्ञान परम्परायाः कृते। तर्हि अनयोर्मध्ये साधुसाधनभावसम्बन्धः भवितुं शक्यते। यथा अष्टाध्यायी अस्ति टु and target language is Sanskrit. So like Ashtadhyayi as an instrument for knowing the Sanskrit, in the same manner, Indian knowledge system is a tool for knowing the Indian intellectual tradition. प्रश्न भारतीय ज्ञान परंपरा किमस्ति? आगम चिन्तन परंपरा, निगम चिन्तन परंपरा, यथा वाङ्मय रूपेण परिविशते शास्त्रस्य परंपरा, काव्यस्य परंपरा, वंशे शास्त्रस्य परंपरा, वंशे शास्त्रस्य परंपरा, एवं सर्वं बहु। परन्तु
ईश्वर चाहेंगे से बड़ी जल्दी हम लोग सोच रहे हैं बिल्डिंग बना लें, फिर हमें हमारा रहेगा आखिर क्या परंपरा का वैश्विक उपादेय तो क्या, तो पूरे वर्ल्ड का वैश्विक उपादेय तो है जिसको चार भागों में बांट सकते हैं। आम भाषायां बच्ची सर्वे जानन्तो मदीया एके सर्वे छात्राः सन्ति मदीयां भाषां ते सम्यक्तया अवगच्छन्ति। तर्हि dogma centered intellectual tradition, this is the first. Dogma centered means religion centered intellectual tradition. Then second one is self-centered intellectual tradition. Self-centered intellectual tradition has started the capitalism, पूंजीवाद. Dogma centered intellectual tradition has started the dharma, Jew, Christian, Islam. I will not say this is the dharma, this is the religion one. And then the third one is matter-centered intellectual tradition. It means social revolution. Marxism is there, Leninism is there, Maoism is there, Ambedkar is there, Gandhi is there. So this is the matter-centered intellectual tradition. And then another one is, we can say, the political-centered intellectual tradition that has created the democracy. But all these intellectual traditions are having the lacuna or lacune. एते अथवा एताः सर्वाः चिन्तन परम्परायाः सन्ति, सर्वासां चिन्तन परम्परायाः दोषाः वर्तन्ते। अतएव अस्माकीना का चिन्तन परम्परा अस्ति, अस्माकीना चिन्तन परम्परा अस्ति स्पिरिचुअल सेंटर्ड इंटेलेक्चुअल ट्रेडिशन, अध्यात्म केंद्रित भारतीय चिन्तन परम्परा। तर्हि अध्यात्म केंद्रित या भारतीय चिन्तन परम्परा अस्ति, अनया चिन्तन परम्परया यत्किमपि विकासः भविष्यति भविष्यति विनिश्रेषत्वं भविष्यति। अतएव मानव कल्याणस्य यत्किमपि लक्ष्यमस्ति तस्य लक्ष्यस्य सम्प्राप्तिः सम्यक्तया भवितुं शक्यते यदि भारतीय ज्ञान परम्परायाः वैश्विक रूपेण यदि अस्य प्रचारः प्रसारः वैज्ञानिकरीत्या तार्किकरीत्या यदि अस्माभिः करणीयः एव। अतएव अस्माकीना या ज्ञान परम्परा अस्ति स्पिरिचुअल सेंटर्ड इंटेलेक्चुअल ट्रेडिशन अस्ति। ज्ञान परम्परा वैश्विक क्रांति संजाता, एका क्रांति अस्ति इंडस्ट्रियल रेवोल्यूशन. It has created the modernism, postmodernism and neo-postmodernism. It has not confined to materialistic development and which has created so many problems like global warming, like ozone degradation, like climate change, like we can say jealousness, unrest and so on. The second revolution is called political revolution. Political revolution has created the democracy, but it has confined to social development and created old bank politics, compromising with ethics or attaining power by group or by group. The third revolution is the social revolution. It has created the ideology, but failed collaboration with grassroots reality. संपूर्ण विश्व क्रांति तो त्रिधा एका क्रांति तो औद्योगिक क्रांति, परंतु औद्योगिक क्रांति है अपनी बहवः दोषाः दृश्यन्ते। द्वितीया क्रांति तो राजनीतिक क्रांति, राजनीतिक क्रांति है बहवः दोषाः दृश्यन्ते। अन्या क्रांति अस्ति सामाजिक क्रांति, सामाजिक क्रांति है बहवः दोषाः दृश्यन्ते। परंतु भारतीय ज्ञान परम्परायाः यदि इदानीं साम्प्रतिके युगे यदि अस्य पालनं भविष्यति तर्हि किं भविष्यति? शैक्षणिक क्रांति भविष्यति। तर्हि अनया शैक्षणिक क्रान्त्या किं भवति? मनुष्यस्य अभिव्यक्तस्य सिद्धिः भविष्यति, निर्देशत्वस्य सिद्धिः भवति। With the help of regulation in education, we can attain the holistic development as well as spiritual development. And this regulation has not been done yet so far. शैक्षणिक क्रांति तो न समझाता, तर्हि भारतीय ज्ञान परम्परा एवं संपूर्ण विश्व के शैक्षणिक क्रांति भवितुं शक्यते। अनया शैक्षणिक क्रान्त्या किं भवति? मनुष्यस्य सर्वकाल्यास्य सम्प्राप्तिः भवितुं शक्यते। अतएव भारतीय ज्ञान परम्परायाः वैश्विकं महत्त्वं दरीदृश्यते। उपसंहारः निगमनं वाक्यं किमस्ति? भारतीय ज्ञान परम्परायाः सम्यक्तया ज्ञानं भारतीय ज्ञान प्रणाल्या एव भवितुं शक्यते। भारतीय ज्ञान प्रणाल्याः विकासः संस्कृत ज्ञान प्रणाल्या एव भवितुं शक्यते। संस्कृत ज्ञान प्रणाली संस्कृत वाङ्मये एव निष्ठा वर्तते। अतएव भारतीय ज्ञान परम्परायाः ज्ञाने संस्कृत ज्ञानस्य अपठ्यायत्वं वर्तते। अपि च भारतीय ज्ञान परम्परया एव विश्वस्मिन्
भवतां समेषां कृते स्वकीयं हार्दिकं कार्तव्यं व्याहरामि जयतु संस्कृतं जयतु अखण्डं भारतं जयतु भारतीया संस्कृतिः जयतु संस्कृत सप्ताह समारोहः सभेयं जयतु इति क्षम् विषयस्य सम्यक् प्रतिपादनाय महोदयानां बहुशो धन्यवादाः। सम्प्रति अस्यां व्याख्यान संगोष्ठ्यां प्रकृतविषयमधिकृत्य व्याख्यानाय केन्द्रीय संस्कृत विश्वविद्यालयस्य गङ्गानाथ महापरिसरे निदेशकपदं समलङ्कृतं व्याकरणशास्त्रविचक्षणं विद्याविनयसम्पन्नं यथा नाम तथा गुणं महाकविभारतेः शब्देषु श्रियः विकर्षत्यपहान्त्यघानि श्रेयः परिस्रौति तनोति कीर्तिम्